नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणं किष्किन्धाकाण्डम् 21 सर्गः। हनुमदाश्वासनं। ततो निपतितां तारां च्युतां तारां इवाम्बरात् शनैराश्वासयामास हनुमान् हरियूतपः। गुणदोषकृतं जन्तुः स्वकर्मफलहेतुकम् अव्यग्रस्तदवाप्नोति सर्वं प्रेत्य शुभाशुभं। शोच्याशोच्यसिकं शोच्यं दीनं दीनानुकम्पसे कस्य को वानुशोच्योऽस्ति देहेऽस्मिन् बुद्बुदोपमे। अंगदस्तु कुमारोऽयं द्रष्टव्यो जीवपुत्रया आयत्यां च विधेयानि समर्थान्यस्य चिन्तय। जानस्यनियतामेवं भूतानामागतिं गतिं तस्मात् शुभं हि कर्तव्यं पण्डितेनैकलौकिकं। यस्मिन् हरिसहस्राणि प्रयुतान्यर्बुदानि च वर्तयन्ति कृतांशानि सोऽयं दिष्टान्तमागतः। यदयं न्यायदृष्टार्थः सामदानक्षमापरः गदो धर्मजिदां भूमिं नैनं शोचितुमर्हसि। सर्वे हि हरिशार्दूलाः पुत्रच्छायं तवाङ्गदः इदं हरिरुक्षराज्यं च त्वक्सनादमनिन्दिते। ताविमौ शोकसन्तप्तौ शनैः प्रेरय भामिनि त्वया परिगृहीतोऽयम् अङ्गदशास्तु मेदिनीं। सन्तदिच्छयता दृष्टा कृत्यं यच्चाभिसाम्प्रतं राज्ञस्तत्क्रियतां तावद् एष कालस्य निश्चयः। संस्कार्यो हरिराजश्च अङ्गदच्चाभिशिष्यताम् सिंहासनगतं पुत्रं पश्यन्ती शान्तिमेष्यसि। सा तस्य वचनं श्रुत्वा भर्तृव्यसनपीडिता अब्रवीदुत्तरं तारा हनुमन्तमवस्थितम्। अङ्गदप्रतिरूपाणां पुत्राणाम् 100 हतस्याप्यस्य वीरस्य गात्रसंश्लेषणं वरं न चाहं हरिराज्यस्य प्रभवाम्यङ्गदस्य वा। पितृव्यस्तस्य सुग्रीवः सर्वकार्येष्वनन्तरः न ह्येषा बुद्धिरास्तेयां हनुमन्नङ्गदं प्रति। पिता हि बन्धुपुत्रस्य न माता हरिसत्तम। न हि मम हरिराजसंश्रयात् क्षमतरमस्ति परत्र चेहवान् अपि मुखहत वीरसेवितं शयनमिदं मम सेवितुं क्षमम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये 24 संहितायां किष्किन्धाकाण्डे हनुमदाश्वासनं नाम 21 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।